ॐ श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्तिमन्तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरान् पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र यङ्लुक् प्रकरणं तिङन्ते यङ्लुक् प्रकरणं पठन्तः स्मः। प्रकरणस्य अस्माकं क्रमे तत्र नवमः पाठः गतपाठः प्रवृत्तः। अस्मिन् नवमे पाठे सर्वादौ तावत् तत्र अस्माभिः ऋगतौ इति धातोः तत्र व्याख्यायाम् उक्तानि अरर्षि अर्यर्षि अररीषि अरियरीषि इत्यादीनि रूपाणि लङः आरभ्य नैव तत्र लटः आरभ्य उक्तानि नाम लटि सिपि इमानि रूपाणि तत्र उक्तानि ईटः पक्षे ईडभावपक्षे च। ततः क्रमशः सर्वाणि अपि रूपाणि अस्माभिः उक्तानि। किञ्च मूले तु तावत् तत्र लिङिष्टिपानिर्देशात् गुणोऽर्थसंयोगाद्योः इति गुणो न रिङ्ग्रलोपः दीर्घः आर्यात् अरयुर्यात् इत्यादीनि रूपाणि साधितानि। किञ्च ततः आरभ्य अग्रेपि नाम लृङ्लकारं यावत् सर्वाणि अपि रूपाणि अस्माभिः अत्र साधितानि। ततः गृहुग्रहणे इत्यस्य धातोः जरगृहीति जरगर्ढि जरगृढः जरगृहति अजरघरट् इत्यादीनि मूले प्रदत्तानि रूपाणि पुरस्कृत्य सर्वाणि अपि रूपाणि अत्र अस्माभिः साधितानि उक्तानि। ततः तत्र उक्तं गृह्णातेस्तु जागृहीति नाम ग्रह उपादाने इति धातोः आरम्भः अस्माभिः यङ्लुकि कृतः। तत्र ईटः पक्षे अस्माभिः जागृहीति इति रूपमेकं साधितम्। अत्रैव अग्रे यत्र सम्प्रसारणविषयः आयास्यति तत्र ऋग्रिक् रीकामपि चर्चा पुनः भविष्यति। अतः तत्र इतोपि तद् विधानम् अस्माभिः अग्रे स्मर्तव्यं भविष्यति। अस्तु, ततः तत्र अग्रे अस्माभिः अधुना रूपाणि अत्र साधनीयानि भवन्ति। परन्तु ततः पूर्वं गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः कथम् आसन् इति अस्माभिः अधुना द्रष्टव्यं वर्तते। तत्र गतपाठस्य अन्ते इमाः पङ्क्तयः आसन्। तत्र रूपाणि एव आसन्, यद्यपि यथा इतः वदामि। एकाजग्रहणे सत्यपि इह यङ्लुकि भष् गुणो यङ्लुकोः इत्यनेन ष्टिपाशपा इति निषेधस्य अनित्यत्वज्ञापनादित्याहुः अजरगृढाम् अजरगृहुः अजरगृहीः अजरघरट् अजरगृढम् अजरगृढः अजरगृहम् अजरगृह्व अजरगृह्म अजरगृह्यात् लुङि अस्तिजोवृत्ते इति नित्यमिटु अजर्गर्हीत् अजर्गर्हिष्यत् गृह्णाते स्त्विति ग्रह उपादाने इत्यस्मादित्यर्थः ऋदुपधोऽयम् अदुपधोऽयम् ईटि आह जागृहीति यमो लुकालुप्तत्वात् तिपः पित्वात् च ग्रहीज्या इति सम्प्रसारणनेति भावः इति एतावान् विशेषः अस्माकं क्रमे गते पाठे तत्र प्रवृत्तः। अधुना तावत् अस्मत्क्रमे
तत्र अग्रिमः पाठः आरब्धो भवति। यङ्लुक् प्रकरणस्य अग्रिमः 10मः पाठः एषः आरब्धो भवति। तत्र व्याख्याता कथयति, किं कथयति चेत् ईडभावे त्वाः जाग्राढीति कथयति। जागृह् इति स्थिते धत्वष्टुत्वढलोपदीर्घाः नाम तदेव होडः इत्यतः आरभ्य ढलोपे पूर्वस्य दीर्घोण इत्यादिकं कृत्वा जाग्राढि इति रूपं भवति। पुनः पुनः अतिशयेन वा गृह्णाति इति अर्थः भवति इति भावः। ततः अग्रे कथयति, द्विवचने कथयति व्याख्याता। जागृह् तस् इति स्थिते आह तसादाविति मूले तसादौ ङिन्निमित्तं सम्प्रसारणम् एवं खलु। तर्हि स्थितिः वर्तते जागृह् तस् सम्प्रसारणं ऋ इत्यस्य रेफस्य ऋ इति सम्प्रसारणं भवति। पूर्वरूपादिकं कृत्वा जागृह् तस् इति जायते। कथयति कृते सम्प्रसारणे ऋदुपधत्वात् ऋगादीनाशङ्क्याः तस्येति। तस्य बहिरङ्गत्वेन असिद्धत्वान् ऋगादयः नाम ऋगादयः न भवन्ति। सद्यः तु न जायमानः वर्तन्ते, अग्रे भवेयुः वा न वा इति द्रष्टव्यम्। अन्येषु लकारेषु तद्द्रष्टव्यं, द्रक्ष्यामः। अस्तु, कथयति तस्य नाम सम्प्रसारणस्य इत्यर्थः। अतः जागृढः इति द्विवचने कथयति। ढत्वष्टुत्वढलोपाः इति सर्वं पूर्ववत्। अग्रे ढलोपे पूर्वस्य दीर्घोणः इति दीर्घस्तु न ऋकारस्य अनण्त्वात् अत्र अण् पूर्वेण एव णकारेण इति भावः। सम्यक्। बहुवचने जागृहति इति रूपं दत्तमस्ति, मूले अपि व्याख्यात्रा अपि। अग्रे कथयति व्याख्याता, ईडभावे नैव सिपः पित्वान् न सम्प्रसारणमिति मत्वाः जागृहीषि मूले रूपं दत्तमस्ति खलु। ईटः पक्षे ईडभावपक्षे जाघ्रक्षीति कथयति। ईडभावे हस्य ढः तस्य कः सस्य शः भष् भावः नाम हस्य ढः होडः तस्य कः षडहो कः सीति भावः तस्य शः सस्य शः आदेशप्रत्ययोः इति भावः भष् भावः केन एकाचो वशो भष् झषन्तस्य स्तुभोः। सम्यक्। अतः जाघ्रक्षि इति मध्यम पुरुषस्य एकवचने रूपद्वयं भवति। द्विवचने जागृढः पूर्वदेव, बहुवचने जागृढा इति च रूपं भवति इति भावः। ततः मूले लुटि उक्तं वर्तते, उक्तानि वर्तन्ते रूपाणि, परन्तु उत्तमपुरुषस्य रूपाणि व्याख्याता कथयन्नस्ति। जाग्रहीमि इति ईटः पक्षे, जाग्रह्मि इति ईडभावपक्षे, द्विवचने जागृह्वः वसि मसि च जागृह्मः अर्थात् बहुवचने। सम्यक्। अग्रे तत्र मूले लुटि जागृहीता इति रूपं दत्तमस्ति। सम्यक्। तत्र अग्रे यः विचारः अस्ति तं विचारं पठित्वा लुटः रूपाणि वदिष्यामः। अग्रे कथयति, ग्रहो लिटि दीर्घः, ग्रहो लिटि इति दीर्घस्तु न, ग्रहो लिटि दीर्घः इति सूत्रं पठितं खलु अस्माभिः। ग्रहः उत्तरस्य ईटः अलिटि दीर्घो भवति इत्युच्यते खलु। गृहीता गृहीतुम् इति खलु उक्तम्। अतः तद्वत् जागृहीता इत्यत्र इति यदुक्तम् उच्यमानं वर्तते, तत्र इटः दीर्घे सति जागृहीता इति कुतो न तत्रैव कथयति। ग्रहो लिटि दीर्घस्तु न। व्याख्याता तत्र किमपि कथयति, कुतः न इति मूले उक्तं खलु। तत्र एकाचित्यनुवृत्तेः कथयति। एकाचो द्वे प्रथमस्य इति सूत्रे हरदत्तेन तथा उक्तत्वात् इति भावः। एवं खलु। अतः तत्र जाग्रहिता इत्येव ईटः ह्रस्वत्वेन ह्रस्वयुक्तत्वेन एव अयं प्रयोगो भवति इति भावः। अग्रे कथयति, माधवस्त्विति माधवस्तु दीर्घमाः कथयति। एकाच ग्रहणं नानुवर्तते इति तदाशयः।
कथयति भाष्यविरुद्धमिति मूले उक्तं खलु, तद्भाष्यविरुद्धम् इति। सम्यक्। अतः अत्र कांश्चन विचारान् इतोपि कथयन् अस्ति। कथयति अग्रे, एकाचो द्वे प्रथमस्य इति सूत्रभाष्ये, नाम तत्र भाष्ये कः विचारः प्रवृत्तः अस्ति इति कथयन् अस्ति। शृणुमः एकवारं। इति सूत्रभाष्ये ग्रह उपादाने इत्यस्मात् यङि सम्प्रसारणे अभ्यासस्य रीकि यङन्तात् जरीगृहीत जरीगृहीतम् एवं खलु। ग्रह उपदाने इति अस्ति, पुनः लिखति उपादाने इति अस्ति खलु। उपदाने इति तु नास्ति खलु, एवं खलु। तत्र यङि यङ्लुकि न यङि इति कथयति। यङि सम्प्रसारणे अभ्यासस्य रीकि यङन्तात् जरीगृहीतम् यङन्ता न यङ्लुङन्तादेव अस्ति, अन्यथा रीगागमः कथं भवेत्। अग्रे च कथयति जरीगृहीतव्यम् इत्यत्र एतेषु प्रयोगेषु जरीगृहीता इति त्रिजन्तः प्रयोगः यङ्लुङन्तात्, जरीगृहीतमिति क्तान्तः प्रयोगः, जरीगृहीतव्यमिति तव्यदन्तः प्रयोगः। कथयति इत्यत्र इटो दीर्घः भावं सिद्धवत्कृत्य तत्र दीर्घमाश्रङ्क्य ग्रहोऽङ्गात् परस्य इटो दीर्घः विधीयते। जरीगृह इत्यङ्गं तच्च न ग्रहधातुरिति निरूप्य अङ्गविशेषणसामर्थ्यादेव प्रकृतिग्रहणे यङ्लुङन्तस्यापि ग्रहणमिति नात्र प्रवर्तते इति समाहितं। यङन्ते उक्तः न्यायः यङ्लुङन्तेऽपि जागृहीता इत्यादौ समानः इत्यादि प्रौढमनोरमायां ज्ञेयं। न च हरदत्तमते एकाचग्रहणानुवृत्त्यैवत्र दीर्घनिवारणे सति भाष्योक्तमिदं समाधानं नादरणीयमिति वाच्यम् उपायस्य उपायान्तरदूषकत्वादित्यलम् इति उद्ग्रन्थस्थः अपि कश्चन विचारः, नाम माधवमतम् अत्र खण्डितम् इति अस्ति प्राधान्येन विषयः। अतः जाग्रहिता इत्यादीनि एव रूपाणि अत्र भवन्ति इति भावः। सम्यक्। रूपाणि वदामः। जाग्रहिता, जाग्रहितारौ, जाग्रहितारः, जाग्रहितासि, जाग्रहितास्थः, जाग्रहितास्थ, जाग्रहितास्मि, जाग्रहितास्वः, जाग्रहितास्मः। लुटः विषयविशेषम् उक्त्वा ततः अग्रे लृटि कथयति। किं जाग्रहिष्यति, जाग्रहिष्यतः, व्याख्याता कथयन् अस्ति। जाग्रहिष्यति, जाग्रहिष्यतः, जाग्रहिष्यन्ति, जाग्रहिष्यसि, जाग्रहिष्यत्थः, जाग्रहिष्यथ, जाग्रहिष्यामि, जाग्रहिष्यावः, जाग्रहिष्यामः। समीचीनम्। ततः अग्रे कथयति लोटः रूपाणि कथयन् अस्ति व्याख्याता। मूले तु सम्पन्नः विचारः। मूले तु अग्रिमः धातुः गृधुः अभिकाङ्क्षायाम् इत्यस्य धातोः रूपाणि उच्यमानानि सन्ति। अस्तु। कथयति जागृहीतु, जाग्राढु। सम्यक्। जागृहीतु इति ईटः पक्षे, जाग्राढु इति ईडभावपक्षे, जाग्रीढात् इति तातङः पक्षे, जागृढाम् इति द्विवचने, जागृहतु इति बहुवचने इति प्रथमपुरुषः। हौ अर्थात् मध्यमपुरुषे एकवचने जागृढी एवं खलु। द्विवचने तातङः पक्षे जागृढात्, द्विवचने जागृढं, बहुवचने जागृढ। उत्तमपुरुषे कथयति जाग्रहाणि, द्विवचने न दत्तमस्ति परन्तु अस्माभिः ज्ञेयं जाग्रहाव, बहुवचने जाग्रहाम। इमानि रूपाणि भवन्ति। सम्यक्। लङि कथयति अजागृहीत्। सम्यक्। इति ईटः पक्षे, ईडभावपक्षे तु हल्यादिना लोपः भविष्यति तकारस्य विकल्पचर्तुद्वारा अजाघ्रट् पक्षे अजाघ्रड् इत्यपि भवति रूपम्। सम्यक्। द्विवचने अजागृढाम् इति कथयति। बहुवचने
नैव अजाघृडामिति द्विवचने खलु। ततः प्रकृते बहुवचनस्य रूपमपि ज्ञेयं, तन्न दत्तमस्ति। अजागृहु इति भवति। इदानीं मध्यमपुरुषस्य एकवचने अजागृहीः पक्षे अजाघ्रट्, द्विवचने अजागृढम् इति व्याख्या अत्र दत्तमस्ति। बहुवचने अजागृढ इति दत्तवान् अस्ति इत्यपि बहुवचनस्य अपि दत्तवान् अस्ति। मध्यमपुरुषस्य तु सर्वाणि उत्तमपुरुषस्य तु सर्वाणि अपि दत्तवान् अस्ति। अजाग्रहम्, अजागृह्व, अजागृह्म, सम्यक्। इति लङ्लकारः विधिलिङ्गि जागृह्यात् इति कथयति। जागृह्यात्, जागृह्यास्तान्, जागृह्यासुः, जागृह्या नैव विधिलिङ्गे खलु। जागृह्यात्, जागृह्यातां, जागृह्युः, जागृह्याः, जागृह्यातं, जागृह्यात, जागृह्यां, जागृह्याव, जागृह्याम, एवं खलु। आशीर्लिङ्गे जागृह्यात्, जागृह्यास्तां, जागृह्यासुः, जागृह्याः, जागृह्यास्तं, जागृह्यास्त, जागृह्यासं, जागृह्यास्व, जागृह्यास्म इति इमानि रूपाणि भवन्ति। ततः अग्रे कथयति लुङि अजागृहीत्। कथयति हम्यन्तक्षण इति न वृद्धिः, अस्ति स्ववृत्ते इति नित्यमीट्। अजागृहिष्यत्, अस्तु आदौ लुङि वदामः। अजागृहीत्, अजागृहिष्टाम्, अजागृहिषुः, अजागृहीः, अजागृहिष्टम्, अजागृहिष्ट, अजागृहिषम्, अजागृहिष्व, अजागृहिष्म। ततः लुङि व्याख्यात्र एकं रूपं दत्तमस्ति। अजागृहिष्यत्, अजागृहिष्यताम्, अजागृहिष्यन्, अजागृहिष्यः, अजागृहिष्यतम्, अजागृहिष्यत, अजागृहिष्यम्, अजागृहिष्याव, अजागृहिष्याम। एवं ग्रह उपादाने इत्यस्य धातोः इमानि रूपाणि भवन्ति। एवं खलु। क्वचित् तत्र सम्प्रसारणे ऋतुपदत्वे लब्धे सत्यपि ऋगादयः नाम ऋक् ऋक् रीक् एते च न भवन्ति, तत्र उक्तमेव सम्प्रसारणस्य बहिरङ्गत्वेन असिद्धत्वं भवति। अतः अत्र तेषां सम्बन्धः नास्ति। समीचीनम्। इदानीम् अग्रिमः धातुः अस्माभिः अत्र पठनीयः वर्तते। व्याख्याता कथयति गृधुः अभिकाङ्क्षायां, तत्र षण्विकरणः गृध्यति, गृध्यत, गृध्यन्ति इत्यादीनि रूपाणि अस्माभिः पूर्वं पठितानि सन्ति। पुनः पुनः अतिशयेन वा गृध्यति इत्येतस्मिन् अर्थे यङि यङ्लुकि च अग्रे व्यवस्था द्रष्टव्या अस्ति। व्याख्याता कथयति गृधुः अभिकाङ्क्षायाम् अस्मात् यङ्लुङन्तात् लटः तिपि का स्थितिः जाता, गृधति ईटि, ईटि आह किं जर्गृधीति, तद् अभ्यासकार्यमपि भविष्यति खलु। गृध गृध, गर्धगृध उर्त्, गर्धगृध, गगृध, कुहोश्चुः, जगृध, ऋगागमः च भविष्यति। इदानीं तत् ऋक् ऋक् रीकः स्मर्तव्यः, ऋग्ऋग्रीकः स्मर्तव्यः, तेषामत्र प्रवृत्तिः भविष्यति। सम्यक्। तर्हि तत्र जर्गृधीति इति उक्तं। कथयति नाभ्यस्तस्यादिविसारधातुः इति न लघुपदगुणः। कुतः? यतः अग्रे ईट् अस्ति अतः। कथयति ईडभावे जर्गर्धीति, अत्र तु गुणः भविष्यति। ईडभावे मूलरूपं दत्तवान् अस्ति खलु, अतः तत्र कथयति आम् किं कथयति नाम जर्गृध् व्याख्याता जर्गृध् ति इति स्थिते झषस्तथोर्धोधः इति तकारस्य धकारः जर्गृध् धि। ततः लघुपदगुणः रपरत्वं पूर्वधकारस्य च जष्टुं जलाञ्चर्जशीतेन जष्टे सति जर्गर्धि इति रूपं भवति इति भावः इति
प्रथमपुरुषस्य एकवचनं सिद्धं, द्विवचने जर्गृद्ध इति कथयति। तसादौ ङित्वान् न गुणः झषस्ततोर्धोधः इति तस्य धः जष्त्वमपि पूर्वधकारस्य जष्त्वमपि द्रष्टव्यम्। अतः जर्गृद्धः इति द्विवचने। बहुवचने मूले जर्गृधति इति रूपं दत्तम् अस्ति। सम्यक् तत्र झस्य अदादेशः दभ्यस्तात् इत्यादिकम् अस्माभिः स्मर्तव्यम्। एवं खलु। ततः अग्रे मध्यमपुरुषस्य एकवचनस्य रूपं तत्र ईटः पक्षे तु उक्तमेव अस्ति मूले जर्गृधीषि। सम्यक् ईडभावपक्षे व्याख्यातरौ उच्यमानं वर्तते। किं कथयति? जर्घर्त्सीति कथयति। जर्गृध सि इति स्थिते गस्य भष् नाम एकाचो भषो भष् झषन्ते स्तुपोः कथयति गस्य भष् घः एवं खलु। गुणः नाम धातोः गुणः लघुपदगुणः। रपरत्वं रपरसन् सः गुणः प्रवर्तते भावः। धस्य चर्त्वं तकारो भवति इति भावः। अतः जर्घर्त्सि इति रूपं जायते। सम्यक्। अग्रे नाम इति तु मध्यमपुरुषस्य एकवचनस्य इमानि रूपाणि उक्तानि सन्ति। एवं खलु। तत्रापि वस्तुतः अस्माभिः इतः पूर्वं ऋकः प्रथमपुरुषे ऋकः ऋकश्च पक्षे अपि रूपाणि वक्तव्यानि सन्ति खलु। तदपि बुद्धौ स्थापनीयम्। अतः तत्र जरिगृधीति जरिगर्धि जरिगर्थः जरिगृधति। इदानीं ऋकः पक्षे वदामि। जरीगृधीति जरीगर्धि ईडभावपक्षे। जरीगृद्धः जरीगृधति इति ईड। इदानीं मध्यमपुरुषस्य एकवचने अपि तथैव। आदौ ऋकः पक्षे वदामः, तदा ऋकः पक्षे वदामः, तदा ऋकः पक्षे अपि वदामः। एतावता अस्माभिः ऋकः पक्षे जर्गृधीषि जर्घर्त्सि इति एकवचनरूपं दृष्टं। ततः द्विवचने जर्गृद्धः बहुवचने जर्गृद्धा। इदानीं ऋकः पक्षे वदामः। जरिगृधीषि जरिघर्त्सि जरिगृद्धः जरिगृद्ध। इदानीं ऋकः पक्षे वदामः। जरीगृधीषि जरीघर्त्सि जरीगृद्धः जरीगृद्ध। इदानीम् उत्तमपुरुषं प्रति आगच्छामः। उत्तमपुरुषस्य रूपाणि अधुना वदामः, यानि व्याख्यातरा उक्तानि सन्ति। यतः अयं ऋकि पूर्वम् एतावता ऋकि एव उक्तवान्, परन्तु अस्माभिः ऋकि चापि रूपाणि वक्तव्यानि सन्त्येव। सम्यक्। तत्र ऋकः ईडभावपक्षे च व्याख्यातादौ कथयन् अस्ति जर्गर्धमि। समीचीनम्। तत्र अग्रे तृतीया संख्या लिखिता अस्ति। त्रीणि इति लिखितम् अस्ति संख्यात्वेन। नाम ऋकः ऋकश्च पक्षे अपि जानन्तु इति भावः। तर्हि ऋकः पक्षे जरिगर्धमि, ऋकः पक्षे जरीगर्धमि। सम्यक्। एवमेव ईटः पक्षे कथयति अग्रे पश्यन्तु। जर्गृधीमि। इदं तावत् ईटि ऋकि च कथयन् अस्ति। एवमेव ऋकः पक्षे जरिगृधीमि, ऋकः पक्षे जरीगृधीमि इति। एवञ्च उत्तमपुरुषस्य द्विवचने कथयति। ऋकः पक्षे जर्गृध्वः, ऋकः पक्षे
जरिगृध्वः रीकः पक्षे जरीगृध्वः एवं रूपाणि भवन्ति। अतः एव अग्रे त्रीणि इति लिखितवान् अस्ति। ततः मसि अपि भवेयुः खलु। तत्र रुकः पक्षे जरगृध्मः, ऋकः पक्षे जरिगृध्मः, रीकः पक्षे जरीगृध्मः एवं रूपाणि भवन्ति। तत्र लिटि अपि त्रीणि रूपाणि रुकः ऋकः रीकश्च पक्षे भवन्ति। अतः त्रीणि इति संख्या लिखिता वर्तते। तत्र क्रीलिटि जरगर्धान् चकार जरगर्धान् क्रीलिटि अपि च रुकः पक्षे जरगर्धान् चकार जरगर्धान् चक्रतुः जरगर्धान् चक्रुः जरगर्धान् चकर्थ जरगर्धान् चक्रतुः जरगर्धान् चक्र जरगर्धान् चकार जरगर्धान् चक्र जरगर्धान् चक्रुः जरगर्धान् चक्रिम। एवं भुविलिटि तत्र ऋकः पक्षे जरिगर्धान् चकार जरिगर्धान् चक्रतुः जरिगर्धान् चक्रुः जरिगर्धान् चकर्थ जरिगर्धान् चक्रतुः जरिगर्धान् चक्र जरिगर्धान् चकार जरिगर्धान् चक्र जरिगर्धान् चक्रुः जरिगर्धान् चक्रिम। रीकः पक्षे जरीगर्धान् चकार जरीगर्धान् चक्रतुः जरीगर्धान् चक्रुः जरीगर्धान् चकर्थ जरीगर्धान् चक्रतुः जरीगर्धान् चक्रुः जरीगर्धान् चकार जरीगर्धान् चकर जरीगर्धान् चक्रुः जरीगर्धान् चक्रिम। समीचीनम्। इदानीं भुविलिटि तत्रापि आदौ रुकः पक्षे जरगर्धां बभूव जरगर्धां बभूवतुः जरगर्धां बभूवुः जरगर्धां बभूविथ जरगर्धां बभूवथुः जरगर्धां बभूव जरगर्धां बभूव जरगर्धां बभूविव जरगर्धां बभूविम। ततः तत्र ऋकः पक्षे जरिगर्धां बभूव जरिगर्धां बभूवतुः जरिगर्धां बभूवुः जरिगर्धां बभूविथ जरिगर्धां बभूवथुः जरिगर्धां बभूव जरिगर्धां बभूव जरिगर्धां बभूविव जरिगर्धां बभूविम। एवं रीकः पक्षे जरीगर्धां बभूव जरीगर्धां बभूवतुः जरीगर्धां बभूवुः जरीगर्धां बभूविथ जरीगर्धां बभूवथुः जरीगर्धां बभूव जरीगर्धां बभूव जरीगर्धां बभूविव जरीगर्धां बभूविम। समीचीनम्। ततः असिलिटि प्रथमतया रुकः पक्षे जरगर्धामासा जरगर्धामासतुः जरगर्धामासुः जरगर्धामासिथ जरगर्धामासथुः जरगर्धामासा जरगर्धामासा जरगर्धामासिव जरगर्धामासिम। एवं खलु। ततः ऋकः पक्षे जरिगर्धामासा जरिगर्धामासतुः जरिगर्धामासुः जरिगर्धामासिथ जरिगर्धामासतुः जरिगर्धामासा जरिगर्धामासा जरिगर्धामासिव जरिगर्धामासिम। इदानीं ऋकः पक्षे जरीगर्धामासा जरीगर्धामासतुः जरीगर्धामासुः जरीगर्धामासिथ जरीगर्धामासतुः जरीगर्धामासा जरीगर्धामासा जरीगर्धामासिव जरीगर्धामासिम इति इमान्यत्र रूपाणि भवन्ति। ततः लुटि अपि अग्रे जरगर्धिता इति रुकः पक्षे उक्त्वा त्रीणि इति संख्या लिखिता वर्तते। रूपाणि वदामः। आदौ रुकः पक्षे जरगर्धिता जरगर्धितारौ जरगर्धितारः जरगर्धितासि जरगर्धितास्थः जरगर्धितास्था जरगर्धितास्मि जरगर्धितास्वः जरगर्धितास्मः। ऋकः पक्षे जरिगर्धिता जरिगर्धितारौ जरिगर्धितारः जरिगर्धितासि जरिगर्धितास्थः जरिगर्धितास्था जरिगर्धितास्मि जरिगर्धितास्वः जरिगर्धितास्मः। ऋकः पक्षे जरीगर्धिता जरीगर्धितारौ जरीगर्धितारः जरीगर्धितासि जरीगर्धितास्थः जरीगर्धितास्था
जरीगर्धिता अस्मि, गर्धिता स्वः, गर्धिता स्मः। समीचीनम्। इदानीं लृटि अपि तत्र त्रिविधानि रूपाणि। आदौ ऋकः पक्षे वदामः, व्याख्यात्र तदेव उक्तमस्ति, जरगर्धिष्यति, तत्रापि तृतीया इति संख्या, त्रीणि इति संख्या लिखिता वर्तते, यतः ऋकः ऋकः रीकश्च पक्षे रूपवैविध्यं भवति अतः। अस्तु, तर्हि जर्गर्धिष्यति, जर्गर्धिष्यतः, जर्गर्धिष्यन्ति, जर्गर्धिष्यसि, जर्गर्धिष्यत्थः, जर्गर्धिष्यथ, जर्गर्धिष्यामि, जर्गर्धिष्यावः, जर्गर्धिष्यामः। सम्यक्। ऋकः पक्षे जरिगर्धिष्यति, जरिगर्धिष्यतः, जरिगर्धिष्यन्ति, जरिगर्धिष्यसि, जरिगर्धिष्यत्थः, जरिगर्धिष्यथ, जरिगर्धिष्यामि, जरिगर्धिष्यावः, जरिगर्धिष्यामः। रीकः पक्षे जरीगर्धिष्यति, जरीगर्धिष्यतः, जरीगर्धिष्यन्ति, जरीगर्धिष्यसि, जरीगर्धिष्यत्थः, जरीगर्धिष्यथ, जरीगर्धिष्यामि, जरीगर्धिष्यावः, जरीगर्धिष्यामः इति ऋकः पक्षे उक्तानि खलु। रीकः पक्षे अधुना वदामः, जरीगर्धिष्यति, जरीगर्धिष्यतः, जरीगर्धिष्यन्ति, जरीगर्धिष्यसि, जरीगर्धिष्यत्थः, जरीगर्धिष्यथ, जरीगर्धिष्यामि, जरीगर्धिष्यावः, जरीगर्धिष्यामः। सम्यक्। अग्रे लोट् लकारः भवति। तत्र कथयति व्याख्याता, जरगृधीतु त्रीणि, नाम ईटः पक्षे, ऋकः च पक्षे अत्र उक्तं वर्तते, ऋकः रीकश्च पक्षे अपि भवति। सम्यक्। एकवचने तर्हि जरगृधीतु, जरिगृधीतु, जरीगृधीतु। सम्यक्। द्विवचने तु न उक्तवान्, साक्षात् बहुवचनं प्रति गतवान्। ईडभावपक्षे एकवचने एव प्रचलति विचारः। ईडभावपक्षे जर्गर्धु इत्येकं रूपं, ऋकः पक्षे जरिगर्धु, रीकश्च पक्षे जरीगर्धु। सम्यक्। इदानीं प्रथमपुरुषस्य एकवचने एव तातङः पक्षे जर्गृद्धात्, ऋकः पक्षे, इदं ऋकः पक्षे आसीत्, अधुना ऋकः पक्षे जरिगृद्धात्, अधुना रीकः पक्षे जरीगृद्धात् इति रूपं भवति। समीचीनम्। इति प्रथमपुरुषस्य एकवचनं केवलं सम्पन्नम् एतावता। द्विवचने रूपाणि द्रष्टव्यानि, नाम द्विवचने अपि द्रष्टव्यानि। द्विवचने तत्र जरगृद्धां ऋकः पक्षे, ऋकः पक्षे जरिगृद्धां, रीकः च पक्षे जरीगृद्धाम् इति इमानि रूपाणि। बहुवचने ऋकः पक्षे जरगृधतु, ऋकः पक्षे जरिगृधतु, रीकः च पक्षे जरीगृधतु। सम्यक्। मध्यमपुरुषस्य एकवचने कथयति व्याख्याता, पश्यन्तु। हौ जरगृद्धि, नाम ऋकः पक्षे, ऋकः पक्षे जरिगृद्धि, रीकः च पक्षे जरीगृद्धि। सम्यक्। द्विवचने तत्र जर्गृद्धम् इति ऋकः पक्षे, ऋकः पक्षे जरीगृद्धं, रीकः पक्षे जरीगृद्धं। सम्यक्। ततः बहुवचने, मध्यमपुरुषस्य बहुवचने एवं खलु, मध्यमपुरुषस्य बहुवचने एवं खलु, तत्र ऋकः पक्षे जर्गृद्धा, ऋकः पक्षे जरिगृद्धा, रीकः पक्षे जरीगृद्धा। सम्यक्। ततः लोटि तत्र रूपाणि सन्ति। व्याख्यात्र जरगृधानि इति
एकं रूपम् उक्तं वर्तते। त्रीणि रूपाणि एकवचने भवन्ति। ऋकः पक्षे जरिगृधानि, रीकः पक्षे जरीगृधानि, द्विवचने ऋकः पक्षे जरगृधाव, ऋकः पक्षे जरिगृधाव, रीकश्च पक्षे जरीगृधाव। एवं खलु? एवमेव तत्र बहुवचने ऋकः पक्षे जरगृधाम, ऋकः पक्षे जरिगृधाम, रीकश्च पक्षे जरीगृधाम इति इमानि अत्र रूपाणि भवन्ति। सम्यक्। इदानीम् अग्रे कथयति व्याख्याता लङि तिपि ईट् अजर् गृधीत् इदं रूपं मूलेऽपि दत्तमस्ति। ऋकः पक्षे, ऋकः पक्षे अजरि गृधीत्, अजरि गृधीत्, ऋकः पक्षे। अधुना रीकः पक्षे कथयामः, अजरी गृधीत् इति रीकश्च पक्षे। सम्यक्। इति एकवचने ईटः पक्षे सम्पन्नानि। ईडभावे, ईडभावे इति मूले पश्यन्तु। ईडभावे गुणः, हल्ङ्यादिलोपः, भष्भावः, जस्तुचर्त्वे अजर्घर्त् इति मूले उक्तम् अस्ति। व्याख्याता अत्र क्रमशः प्रक्रियां सरलीकृत्य दर्शयन् अस्ति। कथयति अजर्गृधत्, अजर्गृध एतावत् पर्यन्तं तु जानीमः। अजर्गृधत् इति स्थिते पित्वात् पित्वात् अनित्वात् गुणे अजर्गर्धत् रपरत्वे, नाम रपरत्वं जायते। हलङ्यादिना तकारलोपे अजर्गर्ध पदान्तात् वा गकारस्य भषघकारः, पदान्तत्वात् गकारस्य भषघकारः, अतः अजर्घर्त्। सम्यक्। घस्य जष्ट्वेन दकारः, एवम् अजर्घर्, एकक्षणं, धस्य जष्ट्वेन दकारः अजर्घर्द्, तस्य वावसाने इति चर्तुविकल्पः इत्यर्थः। अतः अजर्घर्द् अजर्घर्त् इति रूपाणि अत्र भवन्ति। एवं लङि प्रथमपुरुषस्य एकवचने एव ईटः अभावपक्षे अयं विचारः कृतः वर्तते। अजर्घर्त् इति कथयति रातसस्य इति नियमान् न संयोगान्तलोपः। एवं खलु? अग्रे कथयति अजर्गृद्धाम्। परन्तु एकः विषयः इतोपि अस्ति खलु। अजर्घर्त् इति जातं खलु, अत्र ऋकः पक्षे अपि रूपं भवेत् खलु। अजरिघर्त्, रीकः पक्षे अजरीघर्त् वा न वा इति तत्र ऋकः पक्षे यथा रूपाणि साधितानि तद्वत् स्युः वा? सत्यं भवन्त्येव खलु, यतोहि ऋगागमेनापि भाव्यं रीगागमेनापि भाव्यमेव। एवं खलु? ततः अधुना द्विवचने पश्यामः। तत्र व्याख्याता कथयति अजर्गृद्धाम् इति ऋकः पक्षे, ऋकः पक्षे अजरिगृद्धाम्, रीकः पक्षे अजरीगृद्धाम्। सम्यक्। बहुवचने कथयति अजर्गृधुः इति ऋकः पक्षे, ऋकः पक्षे अजरिगृधुः, रीकः पक्षे अजरीगृधुः। समीचीनम्। इति प्रथमपुरुषस्य रूपाणि एतावता सम्पन्नानि। सिपि इदानीं लङ्लकारस्य मध्यमपुरुषविषये अयम् अग्रे चर्चां कुर्वन्नस्ति। कथयति सिपि ईडभावपक्षे अजर्गृध् स् इति स्थिते गुणे ईडभावपक्षे चिन्तयन्नस्ति इत्यपि स्मरन्तु। तर्हि गुणः जातः रपरसन्, रपरत्वे रपरसन् गुणः प्रवृत्तः। का स्थितिः जाता? अजर्गर्ध् स्, हलङ्यादिलोपे भष्भावे अजर्गर्ध्
अजर्घर्ध इति धस्य जष्ट्वे अजर्घर्द तस्य चर्तुविकल्पे अजर्घर्त् पूर्वदेव रूपं सिद्धवत् कृत्याः अजर्घर्त् इति पूर्वदेव भवति इति ईडभावपक्षे। ईटः पक्षे तु नोक्तवान् अस्ति, तानि अपि वदिष्यामः। किं कथयति? सिपि दश्च इति पक्षे ऋत्वमिति। एवं खलु? नाम पाक्षिकं ऋत्वं भवति। सिपि दश्च इति पक्षे ऋत्वं कथयति। तथा च अजर्घर् ऋ इति स्थिते रोरि इति लोपे तदनन्तरं का स्थितिः जाता? अजर्घर् ढ्रलोपे पूर्वस्य दीर्घोणः इति दीर्घे अजर्घार् शिष्टरेफस्य विसर्गे अजर्घाः इति रूपम् इत्यर्थः। समीचीनम्। इति ईडभावपक्षे इदं रूपम् एतावता सिद्धम्। तत्र द्विवचनं प्रति गमनात् पूर्वम् अस्माभिः ऋकः पक्षे अपि च रीकः पक्षे अपि अत्र रूपं द्रष्टव्यं खलु। तत्र ऋकः पक्षे अजरिघाः, रीकश्च पक्षे अजरीघाः इति च रूपं भवति। समीचीनम्। इति मध्यमपुरुषस्य सिपि नाम एकवचने मध्यमपुरुषस्य एकवचने इमानि रूपाणि सिद्धानि सन्ति। इदानीम् अत्र ईटः पक्षे अपि रूपाणि भवन्त्येव खलु। तत्र मध्यमपुरुषे द्विवचने ऋकः पक्षे अजर्गृद्धम् इति रूपं दत्तमस्ति व्याख्यात्रा। समीचीनम्। तदनन्तरं बहुवचने अजर्गृद्धा, अत्र ऋकः पक्षे अपि वक्तव्यं खलु। द्विवचने अजरिगृद्धं, रीकः पक्षे अजरीगृद्धं, बहुवचने अपि ऋकः पक्षे अजरिगृद्ध, रीकः पक्षे अजरीगृद्ध, एवं रूपाणि। ततः अग्रे उत्तमपुरुषस्य रूपाणि कथितवान् अस्ति व्याख्याता, परन्तु वयम् एषः ऋकः पक्षे एव उक्तवान् अस्ति, परन्तु वयं ऋकः रीकश्चापि पक्षे रूपाणि वदामः। तत्र ऋकः पक्षे अजर्गृधं, ऋकः पक्षे अजरिगृधं, रीकः पक्षे अजरीगृद्धम्, अजरीगृधम्, एवं खलु। वसि व्याख्यातः ऋकः पक्षे उक्तमस्ति रूपम् अजरीगृध्व। समीचीनं। ऋकः पक्षे अजरीगृध्व, रीकः पक्षे अजरीगृध्व, एवमेव बहुवचने अपि। तत्र कश्चन दोषः जातः अस्ति लेखने, मम पुस्तके भवतामपि अस्ति चेत् परिष्कुर्वन्तु। अजर्गृध्म इति स्यात्, रेफः उपरि स्थापनीयः भवेत्। अजर्गृध्म ऋकः पक्षे, अजरीगृध्म रीकः पक्षे अजरीगृध्म, एवं रूपाणि अत्र ज्ञातव्यानि। समीचीनम्। इमानि लङि रूपाणि भवन्ति। अग्रे लकारः भवति विधिलिङ् लकारः। समीचीनं। तत्र व्याख्याता तु अग्रे लुङः विषये चर्चां कुर्वन् अस्ति। मूले अपि लुङः विषये एव चर्चा क्रियमाणा वर्तते। वयं तावत् इदानीं विधिलिङि आशीलिङि अपि रूपाणि कथयिष्यामः। विधिलिङि तत्र आदौ ऋकः पक्षे वदामः। जर्गृध्यात्, जरिगृध्यात्, जरीगृध्यात्, नैव, आदौ सर्वाणि ऋकः पक्षे, तदनन्तरं सर्वाणि ऋकः पक्षे, तदनन्तरं सर्वाणि रीकः पक्षे वदिष्यामः। जर्गृध्यात्, जर्गृध्यातां, जर्गृध्युः,
जर्गृध्याः जर्गृध्यातं जर्गृध्याता जर्गृध्यां जर्गृध्याव जर्गृध्याम। समीचीनं। ततः ऋकः पक्षे जरिगृध्यात् जरिगृध्यातां जरिगृध्योः जरिगृध्याः जरिगृध्यातं जरिगृध्याता जरिगृध्यां जरिगृध्याव जरिगृध्याम। समीचीनं। रीकः पक्षे जरीगृध्यात् जरीगृध्यातां जरीगृध्युः जरीगृध्याः जरीगृध्यातं जरीगृध्याता जरीगृध्यां जरीगृध्याव जरीगृध्याम। समीचीनम्। आशीर्लिङ्गे ऋकः पक्षे जर्गृध्यात् जर्गृध्यास्तां जर्गृध्यासुः जर्गृध्याः जर्गृध्यास्तं जर्गृध्यास्ता जर्गृध्यासं जर्गृध्यास्व जर्गृध्यास्म। ऋकः पक्षे जरिगृध्यात् जरिगृध्यास्तां जरिगृध्यासुः जरिगृध्याः जरिगृध्यास्तं जरिगृध्यास्त जरिगृध्यासं जरिगृध्यास्व जरिगृध्यास्म। समीचीनं। ततः रीकः पक्षे जरीगृध्यात् जरीगृध्यास्तां जरीगृध्यासुः जरीगृध्याः जरीगृध्यास्तं जरीगृध्यास्ता जरीगृध्यासं जरीगृध्यास्व जरीगृध्यास्म। समीचीनम्। इमानि रूपाणि भवन्ति। लुङि कथयति व्याख्याता लुङ्याः अजर्गर्धीत् इति मूले अस्ति खलु। कथयति अस्ति चो वृत्ते इति नित्यमीट् इति। नाम एतद् ऋकः पक्षे रूपद्वयं मूले उक्तमस्ति। अजर्गर्धीत् अजर्गर्धिष्ठां वदामः आदौ रूपाणि। अजर्गर्धीत् अजर्गर्धिष्ठाम् अजर्गर्धिषुः अजर्गर्धीः अजर्गर्धिष्ठम् अजर्गर्धिष्ठा अजर्गर्धिषम् अजर्गर्धिष्व अजर्गर्धिष्म। ऋकः पक्षे अपि वदामः। अजरिगर्धीत् अजरिगर्धिष्ठाम् अजरिगर्धिषुः अजरिगर्धीः अजरिगर्धिष्ठम् अजरिगर्धिष्ठा अजरिगर्धिषम् अजरिगर्धिष्व अजरिगर्धिष्म। ऋकः पक्षे अजरीगर्धीत् अजरीगर्धिष्ठाम् अजरीगर्धिषुः अजरीगर्धीः अजरीगर्धिष्ठम् अजरीगर्धिष्ठा अजरीगर्धिषम् अजरीगर्धिष्व अजरीगर्धिष्म। ततः अग्रे लृङ् लकारः भवति अन्तिमः लकारः। अस्य आदौ ऋकः पक्षे रूपाणि वदामः। अजर्गर्धिष्यत् अजर्गर्धिष्यताम् अजर्गर्धिष्यन् अजर्गर्धिष्यः अजर्गर्धिष्यतम् अजर्गर्धिष्यता अजर्गर्धिष्यम् अजर्गर्धिष्याव अजर्गर्धिष्याम। सम्यक्। ऋकः पक्षे कथयामः अजरिगर्धिष्यत् अजरिगर्धिष्यताम् अजरिगर्धिष्यन् अजरिगर्धिष्यः अजरिगर्धिष्यतम् अजरिगर्धिष्यत अजरिगर्धिष्यम् अजरिगर्धिष्याव अजरिगर्धिष्याम। ततः ऋकः पक्षे कथयामः अजरीगर्धिष्यत् अजरीगर्धिष्यताम् अजरीगर्धिष्यन् अजरीगर्धिष्यः अजरीगर्धिष्यतम् अजरीगर्धिष्यत अजरीगर्धिष्यम् अजरीगर्धिष्याव अजरीगर्धिष्याम। समीचीनम्। इति ऋदुपदे अस्मिन् धातौ अस्माभिः ऋग्ऋकौ च लुकि इति अनेन सूत्रेण ऋकः ऋकः ऋकश्च पुनः तत्र प्रवृत्तिः दृष्टा। एवं खलु। सर्वेषु लकारेषु तत्र रूपाणि उक्तान्येव। अग्रे अधुना कोऽयं विशेषस्तत्र वर्तते इति द्रष्टव्यम्। अग्रे पाप्रच्छीति इति कथयति। नाम प्रच्छज्ञीप्सायाम् इति धातुः पूर्वं पठितः खलु। पृच्छति पृच्छतः पृच्छन्ति। तत्र पुनः पुनः अतिशयेन वा पृच्छति इत्येतस्मिन् अर्थे अग्रे रूपाणि सन्ति। कथयति प्रच्छज्ञीप्सायाम् इत्यस्मात् लुङन्तात् लिटस्तिपि ईटि रूपं किं पाप्रच्छीति ईडभावे आह पापृष्टीति। तत्र व्रश्च व्रश्च इति छस्य शः पाप्रच्छ इति भवति खलु। पाप्रच्छ ति छस्य शकारः पाप्रश् ति छकारः एव न तिष्ठति चेत् तुगपि न तिष्ठति। एवं खलु। तकारस्य ष्टुत्वेन टकारः पाप्रष्टि। छोः इति छस्य शकारस्तु नात्र भवति। तस्य अनुनासिकादौ प्रत्यये कौझलादौ किनिङ् इति च विहितत्वात् अतः छोषुडनुनासिके इति सर्वमत्र न भवति इति भावः। सम्यक्। अतः पाप्रष्टि इति। अग्रे कथयति ननु
तिपः पित्वेन ङित्वाभावात् ग्रहिजा वैवदिवष्टि इति सम्प्रसारणाभावेपि तसो ङित्वात् नाम द्विवचने उच्यमानमस्ति। तसो ङित्वात् सम्प्रसारणं दुर्वारमित्यतः तसादाविति मूले पश्यन्तु। तसादौ ग्रहिज्या वैवदिः वष्टि इति सम्प्रसारणं न भवति। कुतः? स्थिपानिर्देशात् कथयति। ग्रहिजा वैवदिवष्टि इति सूत्रे पृच्छति इति स्थिपानिर्देशादित्यर्थः। इदानीं ज्ञायते खलु किमर्थं स्थिपा तत्र धातवः निर्दिष्टाः भवन्ति। सम्यक्। अतः तत्र पञ्चैतानेन यङ् लुकि इति यत् कथितं तत्र तद् वस्तुतः सूत्रकारस्य एव वचनमित्येव वक्तव्यम्। एतत् तस्य व्यवहारः तथा ज्ञायते। यद्यपि पृच्छति इत्यस्य स्थिपानिर्देशे अन्यानि अपि प्रयोजनानि भवितुमर्हन्ति, परन्तु अत्रापि प्रयोजनम् अस्ति, प्रबलम् अस्ति च, प्रबलं च अस्ति। समीचीनम्। आम्, तर्हि व्याख्याता किं कथयति? नाम तसादौ अयं विशेषः उक्तः। क्षोः षूडनुनासिके इति शः मूले एकवारं पश्यामः। इति शः व्रश्च इति शः पापृष्टः पापृच्छति। आम्, तर्हि तत्र क्षोः षूडनुनासिके इति शः इति इत्यनेन तत्र पापृष्टः इत्यनेन यः छकारः वर्तते खलु, तस्य छकारस्य स्थाने शकारादेशः जायते। का स्थितिः जायते? पाप्रश्त, तस्य इदानीं प्राप्रश इत्येतस्य शकारस्य व्रश्च इत्यादिना सूत्रेण षत्वं भवति। पाप्रश्त, पापृष्ट विभक्तिकारे कृते पापृष्टः इति सिद्ध्यति। सम्यक्। द्विवचने पापृष्टः इति रूपं सिद्धम्। अत्र ऋकः रिकः रीको वा प्रसङ्गः नास्ति। एवं खलु? यतोहि निमित्तानि न सन्ति। ऋदुपधत्वं नास्ति, न च तत्र किमिति चेत् ऋकारान्तत्वं वा अस्य धातोः वर्तते। समीचीनं। ततः बहुवचने मूले रूपं दत्तमस्ति। पापृच्छति, तत्र कथयति अदभ्यस्तात् इति। अत् नाम झस्य अद् भवति इति भावः। सम्यक्। मध्यमपुरुषस्य एकवचने रूपं कथयति एवं। पाप्रच्छीषि मूले इदं रूपं न दत्तमस्ति। कथयति सिपि ईडभावे तु क्षोषूडनुनासिके इति छस्य नशः सिपो झलादित्वे ङित्वा भावात्। किन्तु व्रश्च इति ष एव षडहोः कः इति षस्य कः सस्य षत्वं पाप्रक्षि इति रूपं भवति इति भावः मध्यमपुरुषे। द्विवचने पापृष्ठः, बहुवचने पापृष्ठ इति मध्यमपुरुषः अपि सम्पन्नः। उत्तमपुरुषे कथयति पाप्रश्मि, मूले अस्ति खलु पाप्रश्मि। कथयति अनुनासिकप्रत्ययपरकत्वात् छस्य क्षोः षूडनुनासिके इति श इति भावः पाप्रश्मि इति भवति। एवं खलु? ततः अग्रे कथयति पाप्रच्छ्वः नाम द्विवचने मूले रूपं दत्तमस्ति खलु। पाप्रच्छ्वः कथयति अत्र क्षोः षूडनुनासिके इति नशः वसो झलादित्वा भावात् नाम निमित्तानि न लभ्यन्ते। अतः अग्रे पाप्रश्म इति बहुवचने इति कथयति अनुनासिकादिप्रत्ययपरकत्वात् छस्य शः इति कथयति। क्व? पाप्रश्मः इत्यत्र। सम्यक्। इति लट्लकारस्य इमानि रूपाणि भवन्ति। लिटि तत्रापि क्रीलिटि आदौ रूपाणि वदामः। पाप्रच्छाञ्चकार पाप्रच्छाञ्चक्रतुः पाप्रच्छाञ्चक्रुः पाप्रच्छाञ्चक्रथ पाप्रच्छाञ्चक्रथुः पाप्रच्छाञ्चक्र पाप्रच्छाञ्चकार पाप्रच्छाञ्चकर पाप्रच्छाञ्चगृह पाप्रच्छाञ्चगृम। भुविलिटि पाप्रच्छां बभूव पाप्रच्छां बभूवतुः पाप्रच्छां बभूवुः पाप्रच्छां बभूविथ पाप्रच्छां बभूवथुः पाप्रच्छां बभूव पाप्रच्छां बभूव पाप्रच्छां बभूविव पाप्रच्छां बभूविम। असिलिटि
पाप्रच्छामास पाप्रच्छामासतुः पाप्रच्छामासुः पाप्रच्छामासिथ पाप्रच्छामासथुः पाप्रच्छामास पाप्रच्छामास पाप्रच्छामासिव पाप्रच्छामासिम। एवं खलु। लुटः रूपं दत्तमस्ति पाप्रच्छिता। पाप्रच्छिता पाप्रच्छितारु पाप्रच्छितारः पाप्रच्छितासि पाप्रच्छितास्थः पाप्रच्छितास्थः पाप्रच्छितास्मि पाप्रच्छितास्वः पाप्रच्छितास्मः। लृटि पाप्रच्छिष्यति पाप्रच्छिष्यतः पाप्रच्छिष्यन्ति पाप्रच्छिष्यसि पाप्रच्छिष्यथः पाप्रच्छिष्यथ पाप्रच्छिष्यामि पाप्रच्छिष्यावः पाप्रच्छिष्यामः। समीचीनं। ततः लटः अत्र इमानि रूपाणि लृटि साधितानि खलु। लृटः अनन्तरम् अग्रे लोट् लकारः भवति, तस्य लोट् लकारस्य रूपाणि अधुना कथयामः। तत्र व्याख्याता कथयति पाप्रच्छीतु ईटः पक्षे ईडभावपक्षे पाप्रष्टु तातङः पक्षे पाप्रष्टात् इति प्रथमपुरुषस्य एकवचनं। द्विवचने पाप्रष्टाम् इति कथयति, बहुवचने पाप्रच्छतु इति कथयति। आम् मध्ये तु नाम तत्र अग्रे मध्यमपुरुषे लोटि मध्यमपुरुषे तु कथयति हेर्थिः कथयति। अपित्वेन ङित्वात् झलादित्वात् छस्य शः। एवं खलु। पाप्रच्छ सि पाप्रच्छ हि इति भवति खलु। ङित्वात् झलादित्वात् शस्य च पाप्रश् हि, तस्य प्रश्नवृत्तिः शः पाप्रश् हि। श्रुत्वेन धस्य ढः। धकारः कुतः आगतः? हेर्धिः। एवं पाप्रषद्धि इति भवति खलु, हेर्धिः इति भवति खलु। उझल्भ्यो हेर्धिः। अतः पाप्रषद्धि ढि भवति, पाप्रषढि। शस्य जष्ट्वेन डः पाप्रढि पाप्रढि इति रूपं भवति। किमर्थं पाप्रढि भोः? एकवारं बोधिते सति नावगम्यते वा इति प्रयोगः भवितुमर्हति इति भावः, इति मम प्रयासः अस्तु। इति मध्यमपुरुषस्य एकवचनस्य इदं रूपं भवति। तातङः पक्षे पाप्रष्टात् इति भवेत् खलु। अग्रे द्विवचने पाप्रष्टं, बहुवचने पाप्रष्ट। उत्तमपुरुषे कथयति व्याख्याता पाप्रच्छानि, द्विवचने पाप्रच्छाव, बहुवचने पाप्रच्छाम इत्यपि अवगन्तव्यम्। अग्रे लङि प्रविष्टः व्याख्याता कथयति लङि तिपि ईटि अपाप्रच्छीत्। ईडभावे तु अपाप्रच्छत् इति स्थिते हल्ङ्यादिना तलोपे छस्य शः तस्य जस्तु चर्तवे अपाप्रट्। सम्यक्। द्विवचने अपाप्रष्टां, बहुवचने अपाप्रच्छुः। तथा मध्यमपुरुषस्य कथयति अपाप्रच्छीः, पक्षे अपाप्रट् इति पूर्वदेव प्रक्रिया। द्विवचने अपाप्रष्टं, बहुवचने अपाप्रष्टा इति मध्यमपुरुषः। उत्तमपुरुषे अपाप्रच्छम्, अपाप्रच्छ्व, अपाप्रश्म, अपाप्रश्म वा अपाप्रच्छ्म इत्येव भवेत् वा इति। अपाप्रश्म इति भवति। आं तत्र शत्वं भवति, छो षोडुनासि इति निमित्ते सति इति भावः। अस्तु। लिङि कथयति पाप्रच्छ्यात्। लिङि आदौ पाप्रच्छ्यात् पाप्रच्छ्यातां पाप्रच्छ्युः पाप्रच्छ्याः पाप्रच्छ्यातं पाप्रच्छ्यात पाप्रच्छ्यां पाप्रच्छ्याव पाप्रच्छ्याम। आशीलिङि पाप्रच्छ्यात् पाप्रच्छ्यास्तां पाप्रच्छ्यासुः पाप्रच्छ्याः पाप्रच्छ्यास्तं पाप्रच्छ्यास्ता पाप्रच्छ्यासं पाप्रच्छ्यास्व पाप्रच्छ्यास्म। सम्यक्। लुङि कथयति अपाप्रच्छीत्। अस्ति जो प्रकृतेति नित्यमीट्। अपाप्रच्छीत् अपाप्रच्छिष्टाम् अपाप्रच्छिषुः अपाप्रच्छीः अपाप्रच्छिष्टम् अपाप्रच्छिष्ट अपाप्रच्छिषम् अपाप्रच्छिष्व अपाप्रच्छिष्म इमानि रूपाणि भवन्ति। ततः लृङ् लकारः अग्रे भवति, तस्य एकं रूपं व्याख्यात्रा उक्तमस्ति अपाप्रच्छिष्यत्। सर्वाणि रूपाणि वदामः। अपाप्रच्छिष्यत् अपाप्रच्छिष्यताम् अपाप्रच्छिष्यन् अपाप्रच्छिष्यः अपाप्रच्छिष्यतम् अपाप्रच्छिष्यत अपाप्रच्छिष्यम् अपाप्रच्छिष्याव अपाप्रच्छिष्याम
इमानि अत्र रूपाणि भवन्ति। इदानीम् अग्रे अत्र केचन सैद्धान्तिकाः सन्ति विषयाः उक्ताः, तान् विषयान् वयम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठस्तु तावत् उपसंहृतिं प्रति अस्माभिः नीयते। मङ्गलम्। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवन्तोऽष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च प्रकृते तत्र अस्माकं क्रमे तिङन्ते यङ्लुङन्तप्रकरणस्यास्य अयं दशमः पाठः सम्पन्नो भवति। प्रच्छधातोः सर्वाणि रूपाणि अत्र सम्पन्नानि। अग्रे सैद्धान्तिकाः केचन विषयाः सन्ति, अग्रे च कानिचन सूत्राणि अपि अत्र नूतनानि द्वित्राणि अस्माभिः पठनीयानि भविष्यन्ति। तत्सर्वम् अनुपदमेव अग्रे आयास्यति। नमः सर्वेभ्यः श्रोतृभ्यो भवद्भ्यः। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवन्तोऽष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः।